ओम श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री वेदपुरुषाय नमः। हरि ओम गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वशो मम आहमजानि गर्भधमा त्वमजासि गर्भधमा गायत्री दृष्टुजगदियष्टपङ्क्त्या सह बृहदृष्णिः कपुषोचिभिः शाम्यान्तु त्वादिपदायाश्च कृपला श्रीपदायाश्च कृपलाः विक्षन्दायाश्च सछन्दाः शोचिभिः शाम्यान्तु त्वा शास्तोमाः छन्दस आवृतः सह प्रमारिषयः शुक्लदैव्याः पूर्वेखां बन्धामनुदृश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् ॐ जग्याग्रतो दूरमुदैति दैवान्तदुषुतस्य रथैवैति दूरङ्गमञ्ज्योतिघान् ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे गृह्णन्ति विदते कुलीराः पूर्वान्यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्ज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमिदं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्वनिरहितममृते यद सर्वं येन जगत्स्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋषः सामयजो कुङ्कुजस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चिदगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु शुभारथिरश्वानिव जन्मनुख्यान्ये नीयते भेषु विर्वाजिनैव हृत्प्रतिष्ठाञ्जलिरञ्जलिष्ठां तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातः शभूमिकं सर्वसृष्टिवाद्यतिष्ठदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यक्षभाव्यं होतामृतत्वशेषानो जगन्नेनातिरोहति एतावार्ष्य महिमातो जायांश पुरुषः पादोश विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौदैपुरुषः पादोषेह भवत्पुनः ततो विग्वाङ्गरामशासनानशने अभिततो विराड जायत विराजो अधिगोरुकः शजातो अत्यर्जतपश्चात् भूमिमतो पुरः तस्माद्न्यात् सर्वहुतः संहृतं मृगदाज्यं वसुस्तांशले वायुया नारायण्याग्राम्याश्च ये तस्माद्न्यात् सर्वहुतरिचः सामानि जग्निरे छन्दा पुंसि जग्निरे तस्माद्दजायत तस्मादश्वा अजायन्त ये केचो भयादतः गावो अग्निरे तस्माज्जाता अजावयः तन्यनं मर्हिर्ग्रोषन्मुरुघञ्जातमरतः तेन देवा अयजन्त साध्यारिकस्य ये जपुरुखं व्यदलोकतिधाव्यकल्पयन्नामुखं किं स्यासीत् किं बाहो किमोरोपादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ओरोदस्य ध्रुवैष्यः प्रजाङ्कुशूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुष्य प्राणस्य मुखादनिरजायत नाभ्या आसीदन्तरिक्षगुं शीर्षोद्योः समवर्तता पृथिव्यां वो मृगिशः श्रोत्रा तथा लोकाः पुरुषेण हविखा देवाजन्मतन्वत वसन्तो शासीदाज्यं ग्रीग्मैर्मः शर्धभिः सप्तास्यासन् परिधस्त्रिः सप्तसमिधः कृताः देवाजन्यन्तन्वाना अवध्नन् पुरुषं पशुं यत्रेण जन्मयजन्त देवास्तानि धर्माणि प्रथमान्यासन्ना ते हनकं महिमानः सचन्तपूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृतः पृथिव्यैरथाश्च विश्वकर्मणः सम
वर्तताग्रे तस्य दुष्टाविदधद्रूपमेति तन्मतस्य देवत्वमाजानमरे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्ताता तमेव विद्वाति मृत्युमेति नान्यः पन्था क्रियते अनाय प्रजापतिशरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वाजो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वजो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्रह्मं जनयन्तो देवा अग्रे तरुवन्नाजस्त्वैवं ब्रह्मणो विद्यातस्य देव अशन्वसे श्रीष्यते लक्ष्मीश पत्न्या महोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनव्यातं माश्रामिघाड मुम्मैघाड सर्वलोकं मैघाड हरिः ओं मा आसो शिशानो मृगभो न भीमो घना घनः क्षोभणश्चरिखडीनां मा सङ्क्रन्दनो निमिखये कवीरः शतगुंसेन अजस्सातमिन्द्रः सङ्क्रन्दनेनानिमिखेण शृणुनादुकारेण दुश्चवनेन शृणुनादनिन्द्रेण जयतशाधन्युधो नरैकोस्तेन विष्णाशैकोस्तैः शनिघं युर्वशिष्टमुसृष्टा सयुध इन्द्रो गणेन शको सृष्टनिसोमपाबाहुर्षड्ग्रधन्वा प्रतिहिता वीरस्ता बृहस्पते परिदीयारतेन रक्षो मित्रा अपराधमानः प्रभञ्जन्सेनाः प्रमिणो युधा जयन्नस्माकमेघविदारथानां मा बलविद्याय सविरः प्रवीरः शाश्वान्वागीशः मानवग्रहः अभिवीरो अभिशुभासहो जाजैत्रमिन्द्ररतनाजितगोविद गोत्रभिदङ्गोविदं वज्रबाहुञ्जयन्तमप्रमिडन्तमोजसा इमगुंशजाता अनुवीरयत्वमिन्द्रगुंशखायो अनुषगुंरभ्रह्मा अभिगोत्राणि सहसागाः मानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रियतनागाढर्योऽस्माकगुंसेन अवतु प्रैसो इन्द्राशान्येता बृहस्पतिरक्षिणायुनः पुरयेतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तब्रह्मा इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता कुशभौरम्मा महामनसाम्भुवनश्यवानां गोपो देवानां जयतामुदधात उद्धरितयमघवन्नायुधानुषद्वनां मामगानां मनाकुशे मित्रहन्वाजिनां वाजिनान्युरथानां जयतां जन्तु गोखाः अस्माकमिन्द्रः समृजे कुल्वजे कुष्माकञ्जायिकावस्था जयन्तोऽस्माकं वीरा उत्तरे भवन्तु स्मा उदेवा अवताहमेको अमीखाञ्चित्तं प्रतिलोभयन्ते ग्रहाणाङ्गानि परेहि अविप्रेहि निर्दाशुशोकैरन्धेना मित्रस्तमसा सचन्तं अवशिष्टा परापत सर्वे ब्रह्मशकुंशिरे लक्षामित्रा प्रवदश्वमामेकां कञ्चमोचिकाः पेता जयता नर इन्द्रो वः सर्वरिक्षतु ग्रामः सन्तु वाहवो नाधिक्या यथा शत असौ यसेना मरुतः परेखामयैति न ओजसा स्वर्धमाना ताङ्गो हततमसा पव्रतेन यथामि अन्यन्न जानन्न यत्र बाणाः सम्पदन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मदिक्षतु विश्वाः शर्मदिक्षतु कर्माणि ते वर्मणाक्षादयामि सोमस्त्वा राजामृतेनानुवस्तां माहुरोर्वरीयो वरुणस्ते गृणोतु जयन्तन्त्वानुदेवा मदन्तो हरिः ओं मा विभ्राट्रियपिबतु सौम्यं मध्वायुधरजनवतावृहुतं मा भातजूतो यो अभिरक्षति मना प्रजाः पुपोखपुरुधा विराजति उर्यं जातवेदसं देवं वहन्ति केतवः ऋषे विश्वाय शौर्यं माजेना पावकचक्षसा भुरण्यन्तञ्जना अनुत्वं वरुणक्ष्यसि आगतगं रथेन शौर्यत्वजा मध्वाजन्नगो
मन्याते तं प्रत्नथायं वेन चित्रं देवानां मातं प्रत्नथा पूर्वथा विश्वदे मथा ज्येष्ठता तिम्बैकसुरेदं प्रतीचेनं मृजनन्तो हसे धुनिमा सुञ्जयन्तमनुजा शुभदशे अयं वेन शोभयत्कृष्णेरभा ज्योतिर्जरायो रजसो विमाने इममपागुसङ्गमे सूर्यस्य शिशुर्नविक्रामतिभिर्यन्ते चित्रं देवानामुदगादनीकं च सर्वदृश्यवर्णस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगं सूर्यात्मा जगतस्ततुर्वश आनविनाभिर्विददेषु स्वस्ति विश्वानरः सविता देवयेतो अपि यथा युवानो मत्स्यधानो विश्वं जगदभिपृथिवे मनीका जगत्यगचरुतहन्नुदगा अभिशोर्या सर्वन्तरिन्द्रदेवसे तरणिर्विश्वधरि सतो ज्योतिकृतशिशोर्या विश्वमाभाशिरोचनं मातसौर्यस्य देवत्वान्तन्महित्वं मध्यागतोर्विततगुं संयभारायरेदयुक्तहरितः सतस्थादाद्रात्रिवासस्तनुते शिवस्मै तं दृश्यवर्णस्य विचिक्षे सूर्योरूपं गृह्णते यौरुवस्ते अनन्तमन्यदुषदस्य पाजः कृष्णमन्यधरितः शम्भरन्ति महाअशि सूर्यबलादित्यमः अशि महस्ते सतो महिमा पश्यते देवमहाअशि वक्षोजस्रवशा महाअशि सुरादेव महाअशि मन्धा देवानामसुजः पुरोहितो विभुयोधिरदाभ्यमाश्रायन्तैव शौर्यं विश्वेदिन्द्रस्य भक्षत वशो निजाते जनमान ओजसा प्रतिभागं नरिधिमादेवा उदिता शौर्यस्य निरगुंहसः विपरीता निरव्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदयोः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मृत्यं च हिरण्येन सविता रथेन देवो याति भुवनानि पश्यन् हरिः ॐ भूर्भुवः स्वः नमस्ते रुद्रमन्यवहुतो दैखवे नमः बाहुभ्यां मुतते नमः जाते रुद्रशिवा तनूरघोरा पापनाशिनी तयानस्तन्वा शन्तमया गिरिशन्ना विशाखशी जामिभं गिरिशन्तास्ते विभटस्तरे शिवाङ्गिर्व्रतां कुरु माहि गुंषि पुरुखं जगत शिवेन वचसात्मा गिरिशाक्षा वदामसि यथा नः सर्वविजगदश्मगुंशुमना असता अधियवोचदधिभक्ता प्रथमो नैर्योऽभिखक अयोक्षसवाञ्जं भयं सर्वाशयातु धाम्यो नराचिः पराशुवा असौजस्ताम्रो अरुणौ तव गृहो सुमङ्गलः जे चैन गौरुद्रा अवितो दिक्षुरिताः सहस्रशो वैखा कुलेडैमहे असौजो वसुपतिनीलरीवो विलोहितः उदैनां गोपा अधिश्रान्नविश्रान्नुदार्यः शरिष्ठो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेघे अधो जेकस्य स्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वं भयो राज्ञो मायास्यते हस्तैकवः पराका भगवो वपाभियन्दनो कपदिनो विशल्यो माणवा उत अनेशन्यस्य जायिकव आभुरस्य निखङ्गलिः जाते हेतेर्मे दुष्टमस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमैक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् दिनत्व विश्वतः अथो जयभुदिस्तवारे अस्मन्निधेहितं मा अवतत्यधनुष्वगं सहस्राक्षसते कुले निषेव्यशल्यानां मुख शिवो नः सुमना भवा नमस्त आयुधाय नाथकाय विष्णवे उभाभ्यां मुदते नमो माहुयां तव धन्वने मानो महान्तमुदमानो अर्भकं मानो क्षन्तमुदमानो क्षितं मानो बधीः पितरं मोतमातरं मानः प्रियस्तन्वो रुद्रलीलिकः मानस्तोके तनये मान आयुकिमानो गोकुमानो श्वेकुरीलिकः मानो वीरानुग्रभामिनो बधीर्यहमन्तः सतमित्वा हवामहे नमो हिरण्यवाहवे
पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्तिञ्जराय त्रिकीमते पतीनां पतये नमो नमो हरिकेशाय पवीतिने पुष्टानां पतये नमो नमो बभ्रुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्रे जगतां पतये नमो नमो रुद्राय तथायिने क्षेत्राणां पतये नमो नमः शोकाय हञ्जैवनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये पारिवस्किताय फलीनां पतये नमो नमो मन्त्रिणे वाणियाय वृक्षाणां पतये नमो नमो क्षेभोखाय ग्रन्थयते पतीनां पतये नमो नमः कृष्णाय तया धावते शत्वनां पतये नमो नमः शहवानाय निर्व्याधिनाभ्याधिनीनां पतये नमो नमो निरङ्गिणे ककुवास्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायोनां पतये नमो नमो निखङ्गिणै बुधिमते शराणां पतये नमो नमः चिरायभ्यो जिघाकुशभ्यो उष्णतां पतये नमो नमो सिंहभ्यो नक्तञ्चरभ्यो विकृन्तानां पतये नमः नमोष्णे गिणे गिरिचराय कुलुञ्चानां पतये नमो नमः युगभ्यो धन्वाय विशवो नमो नमः तन्वानेभ्यः प्रतिदधाने विशवो नमो नमः आयक्षभ्यो गजवो नमो नमो विष्णुभ्यो विद्युर्विशवो नमो नमः शुभभ्यो जागृद्विशवो नमो नमः शयानेभ्यः आसीने विशवो नमो नमः तिष्ठभ्यो धावद्विशवो नमो नमः शभाभ्यः शभापति विशवो नमो नमो श्वेभ्यो श्वपति विशवो नमो नमः व्याधिनीभ्यः विविधन्ते विशवो नमो नमो गुणाभ्यस्त्रिगुणहरे विशवो नमो नमो गणेभ्यो गणपति विशवो नमो नमो व्रातेभ्यो व्रातपति विशवो नमो नमो वृक्षेभ्यो वृषपति विशवो नमो नमो विरूपेभ्यो विश्वरूपे विशवो नमो नमः सेनाभ्यः सेनानि विशवो नमो नमो रथिभ्यो हरते विशवो नमो नमः क्षत्रिभ्यः सङ्ग्रहे त्रिविशवो नमो नमो माभ्योर्भगे विशवो नमः नमस्तक्षभ्यो रथकारे विशवो नमो नमः कुलालेभ्यः कर्मारे विशवो नमो नमो निघातेभ्यः पुण्यक्षे विशवो नमो नमः स्वरिभ्यो मृगै विशवो नमो नमः स्वभ्यः स्वपति विशवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलदेवाय च श्रीगन्धाय च नमः कपतिने च वित्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिविरिष्ठाय च नमो मेढुतमाय च कुमते च नमो स्वाय च वामनाय च नमो यते च वर्गीयसे च नमो वृद्धाय च सव्ये च नमो ज्ञाय च प्रथमाय च नमः सवे चालिराय च नमः शीघ्राय च शीघ्राय च नमः ऊर्म्याय च वशरण्याय च नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च रजाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च परमाय च नमो जघन्याय च पुण्याय च नमः सोभ्याय च प्रतिशजाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वशरण्याय च नमो उर्वर्याय च कल्याय च नमो भान्याय च वृक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः सुकेडाय च सुरथाय च नमः शूराय च वभेदिने च नमो विल्मिने च वशिने च नमो वार्मिणे च परोधिने च नमः श्रुताय च सुतसेनाय च नमो धुन्धव्याय च हनन्याय च नमो शिरवे च वैशाय च नमो निकङ्गिणे च बुधिमते च नमस्तेक्ष्णे घवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः सुभ्याय च पत्याय च नमः काट्याय च लीप्याय च नमः कुल्याय च शर्ष्याय च नमो नादेयाय च वैशन्ताय च नमः गोप्याय च वट्याय च नमो वेद्याय च अर्पयाय च नमो वेद्याय च विद्याय च नमो वार्घ्याय च अर्घ्याय च नमो
सत्याय च रेम्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च भद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च गौरेवधाय च नमो हन्त्रे च हनीयसे च नमो ऋषेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च मूल्याय च नमः स्त्रियाय च प्रेम्याय च नमः चित्र्याय च प्रभाष्याय च नमः किगुंशिलाय च क्षणाय च नमः कपर्दिने च पुनस्तये च नमः हिरण्याय च प्रभृयाय च नमो मृत्याय च गोष्ठ्याय च नमस्तल्प्याय च केशाय च नमो हृदयाय च निवेद्याय च नमः काट्याय च वरेष्ठाय च नमः सुस्याय च हृदयाय च नमः पापुष्याय च रस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च शौर्व्याय च नमः पर्णाय च पर्णशलाय च नमः गुरमाणाय च विघ्नते च नमः किरते च प्रकिरते च नमः नमो नमो वः गिरिकेभ्यो देवानागुरुदयेभ्यो नमो विचिनुकेभ्यो नमो विचिनुकेभ्यो नमः निरतेभ्यः रापे अन्धस्पते दरिद्रनीललोहित आशां प्रजानां मेघां पशूनां माभेर्मारों मोचनः किञ्चन ममता इमा रुद्राय तवशे कपर्दिने क्षयवीराय प्रभरामहे मतिः यथा समसति परे चतुपले विश्वं पुष्टग्रामे अस्मिन्ननातुरं मा जाते रुद्रशिवा तनोः शिवा विश्वाः भेगरी शिवा रुद्रस्य भेगजी तया नो मृडजीवशे परिणो रुद्रस्य एते वृणतु वाग्वेदस्य दोर्मतिरघायोः अवस्थिरा मघगस्तमुपमीरस्तोकाय तनयाय मृडामि दुष्टमशिवदेव शिवो नः सुमना भवा परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं विव्रतागहि विकिरणविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुंहे तयो निमश्वन्निवपन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि ये रुद्रादिवोम्याम्मा तेथागुसहस्रयोजने वधन्वानि कन्वसि अस्मिन् महर्यर्णवेन्तरिक्षे भवा अधिदेखागुसहस्रयोजने वधन्वानि तन्वसि नीलदेवाः सिद्धिकण्ठाधिमगुरुरा उपस्थिताः देखागुसहस्रयोजने वधन्वानि तन्वसि नीलदेवाः सिद्धिकण्ठाः सर्वा अधः चराचराः देखागुसहस्रयोजने वधन्वानि तन्वसि नीलदेवाभिलोहिताः देखागुसहस्रयोजने वधन्वानि तन्वसि ये भूतानामधिपतयो विशिखाचः कपर्दिनः देखागुसहस्रयोजने वधन्वानि तन्वसि ये पदां परिरक्षेलवृदा आयुर्युधा देखागुसहस्रयोजने वधन्वानि तन्वसि ये तीर्थानि प्रचरन्ति शिखास्तानि खण्डिनः देखागुसहस्रयोजने वधन्वानि तन्वसि ये कुर्वन्ति पात्रे कुपिबतो जनान्वा देखागुसहस्रयोजने वधन्वानि तन्वसि जयेतावन्तश भूयागुंसशदिशो रुद्रावितस्थिरे देखागुसहस्रयोजने वधन्वानि तन्वसि नमो सूर्येभ्यो ये दिवि ये खाम्बरिकविगवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेन वन्तु तेन मृडयन्तु ते जन्तिमो यशनो द्वेषितमे कार्यं मे नमोऽस्तु रुद्रेभ्यो येन्द्रक्षे ये खाम्बादैकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेन वन्तु तेन मृडयन्तु ते जन्तिमो यशनो द्वेषितमे कार्यं मे नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां ये खामन्नलिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशो दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेन वन्तु तेन मृडयन्तु ते
तं दिग्मोजस्य नो तिष्ठितमेघाञ्जं वेदमा हरिः ॐ वैघोषोमृते तव मनस्तरो गुरुतः प्रजावन्तः सचेमहि एकदेवप्रभागः शाश्वत्राम्बिकया तञ्जुषुवाैकदेवप्रभागः पुस्ते पशो अपरुद्रमरिमर्यते वन्त्रम्बकं यथा नो वस्यस्तर्यथा नः श्रेयस्कर्यथा न व्यवसाय याता भेखजमसि भेखजङ्गवेशाय पुरुखाय भेखजं मा सुखं मेघाय मेघे त्र्यम्बकं यजामहे सुगन्धिं वशिवर्धनं मा पूर्वारुकमिव बन्धनामृत्योमुक्षीयमामृताता त्र्यम्बकं यजामहे सुगन्धिं परिवेदनं मा उर्वारुकमिव बन्धनामृतोमुक्षीयमामुता एतते ग्रावशन्तेन परो मूल्यवतोति अवततधन्वापि न कावशः कृतिवासा ऐगुं सन्नः शिरोति त्रायुखञ्जमदने कस्यक्षत्रायुखं मा जद्देवे पुत्रायुखं तन्नो सुत्रायुखं मा शिवो नामा शिवैते पिता नमस्ते अस्तु मामायुगंसि निवर्तयाम्यायुगेन्नाद्याय प्रजननाय रायस्वोखाय सुप्रजास्वाय सुवेजाय हरिः ॐ माहुरस्य भीमशतानस्य दोषा सासवाशाभिवाच दक्षिणः स्वाहा अग्निगं हृदये नाशनिगं हृदयाग्रेण पशुपते कृष्णहृदयेन भवन् जगन्नाकर्वमतस्नाभ्यां ईशानं मन्युना महादेववन्तः परश्रियेण देवं परिष्ठुना वसिष्ठः नो शिङ्गीनिकोशाभ्यं माहुरलोहितेन मित्रगं सौवृतेन इन्द्रं दौर्येनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यं प्रमुदा भवस्य कण्टकं मृतस्तन्तः पार्श्वं महादेवस्य यक्षस्य वनिष्ठो पशुपतेः पुरी तथा हरिः ॐ भूर्भुवः स्वः वाजस्य मे प्रसवस्य मे प्रेतस्य मे प्रसीदस्य मे धीतिस्य मे क्रतुस्य मे स्वरस्य मे श्लोकस्य मे श्रवस्य मे श्रुतिस्य मे ज्योतिष्य मे सच्च मे जनेन कृपान्तां मा प्राणस्य मे पानस्य मे ज्ञानस्य मे शुष्य मे चित्तं च आधीतं च मे वाक् च मे मनस्य मे चक्षुष मे श्रोत्रं च मे दक्षस्य मे बलं च मे जनेन कृपान्तां मा ओजस्य मे साक्षम आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे परोगुमि च मे शरीराणि च आयुष्य मे जरा च मे जुनेन कृपान्तां मा ज्येष्ठ्यं च माधिपत्यं च मे मनुष्य मे भामस्य मे मत्स्य मे भस्य मे हेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरिकिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जुनेन कृपान्तां मा श्रियं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे भाष्य मे क्रीडा च मे मोदश्च मे जातं च मे जलिक्यमाणं च मे शोक्तं च मे सुकृतं च मे जुनेन कृपान्तां मा ऋतं च मे वृतं च मे यक्ष्मं च मे नामय च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाय च मे सुदिनं च मे जुनेन कृपान्तां मा सञ्च मे जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे वाक्ष मे शम्भि च मे यातं च मे सोश्च मे प्रसोश्च मे क्षीरं च मे लयश्च मे जुनेन कृपान्तां मा सञ्च मे महश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च मे जुनेन कृपान्तां मा ऊर्च मे सौमिता च मे पयश्च मे रसश्च मे घृतं च मे मधुश्च मे सदिश्च मे शपेदिश्च मे कृतिश्च मे वृष्टिश्च मे जैत्रं च महावीर्यं च मे जुनेन कृपान्तां मा रश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुश्च मे प्रभुश्च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चितं च मे नं च मे चुच्च मे जुनेन कृपान्तां मा पितं च मे वेद्यं च मे भूतं च मे भविकं च मे शुभं च मे शुभयं च मरिद्धं च मर्दिश्च मे कृतं च मे कृतिश्च मे मतिश्च मे सुमतिश्च मे जुनेन कृपान्तां मा बीहश्च मे जवाश्च मे माघाश्च मे तिलाश्च मे मुद्राश्च मे कल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामागाश्च मे नीवाराश्च मे गोधूमाश्च
वनस्पतयश्च मे हिरण्यं च मे श्यामं च मे लोहं च मे सीसं च मे त्रपुच मे धनेन गवान्तां मा अग्निशमापश्च मे वीरुदश्च मामकलश्च मे कृष्णपत्याश्च मे ग्राम्याश्च मे पशवारण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे धनेन गवान्तां मा वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे दश मे मशमैत्या च मे गतिश्च मे धनेन गवान्तां मा अग्निश्च महेन्द्रश्च मे सोमश्च महेन्द्रश्च मे सविता च महेन्द्रश्च मे सरस्वती च महेन्द्रश्च मे पोखा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे धनेन गवान्तां मा मृतश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे धाता च महेन्द्रश्च मे तुष्टा च महेन्द्रश्च मे मारुतश्च महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे धनेन गवान्तां मा पृथिवी च महेन्द्रश्च मे अंतरिक्षं च महेन्द्रश्च मे द्यौश्च महेन्द्रश्च मे शमाश्च महेन्द्रश्च मे नक्षत्राणि च महेन्द्रश्च मे दिशश्च महेन्द्रश्च मे धनेन गवान्तां मा अगंसुश्च मे रश्मिश्च मे लाभ्यश्च मे अधिपतिश्च उपागुंसुश्च मे त्रयामश्च महेन्द्रवायवश्च मे मैत्रा वरुणश्च आश्विनश्च मे प्रतिपृष्टानश्च मे शुक्रश्च मे मन्त्री च मे जनेन गवान्तां मा आग्रणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च महेन्द्राग्नश्च मे महावैश्वदेवश्च मे मध्वतीयाश्च मे निष्क्रेवल्यश्च मे सावित्रश्च मे शाश्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जनेन गवान्तां मा श्रुतश्च मे चमसाश्च मे वायुयानि च मे घोडकश्च मे ग्रावाणश्च मे लिघमणे च मे पूतरि च माधवनीयश्च मे वेदिश्च मे वरेश्च मे बलितश्च मे स्वगाकारश्च मे जनेन गवान्तां मा अग्निश्च मे गान्वश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे द्यौश्च मे कुलयः सुपरयो दिशश्च मे जनेन गवान्तां मा घृतं च मरितश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वशी वेदयरथमे च मे जनेन गवान्तां मा एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश मे त्रयोविंशतिश मे पंचविंशतिश मे पंचविंशतिश मे सप्तविंशतिश मे नवविंशतिश मे एकत्रिंशतिश मे त्रयस्त्रिंशतिश मे जनेन गवान्तां मा चतुर्दश मे ष्टौ च मे द्वादश च मे षोडश च मे विंशतिश मे चतुर्विंशतिश मे अष्टाविंशतिश मे द्वात्रिंशतिश मे खट्टिंशतिश मे चतुर्विंशतिश मे चतुश्चत्वारिंशतिश मे अष्टाचत्वारिंशतिश मे जनेन गवान्तां मा प्रविश्च मे त्रयीच मे द्वितीयवाच्च मे द्वितीयोहि च मे पञ्चाविच मे त्रिवत्सश्च मे तृतीयवाच्च मे तृतीयोहि च मे जनेन गवान्तां मा पञ्चवाच्च मे पञ्चोहि च मोक्षा च मे वसाश्च मरिगवश्च मे देहश्च मे नड्वाश्च मे धेनुश्च मे जनेन गवान्तां मा भाजाय स्वाहा प्रथमाय स्वाहा पिजाय स्वाहा ऋतवे स्वाहा वशवे स्वाहा पतये स्वाहा हेमुद्राय स्वाहा मुग्धाय वैनगंसिनाय स्वाहा विनगंसिनान्त्यायनाय स्वाहा अन्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा यन्ते रान्वित्राय यन्तासि जमनोर्जे त्वा विश्रेत्वा प्रजानां त्वाधिपत्याय आयुर्जनेन कल्पतां प्राणोजनेन कल्पतां चक्षुजनेन कल्पतां श्रोत्रञ्जनेन कल्पतां वाग्जनेन कल्पतां मनोजनेन कल्पतां आत्माजनेन कल्पतां ब्रह्माजनेन कल्पतां ज्योतिर्जनेन कल्पतां विश्वजनेन कल्पतां पृष्ठजनेन कल्पतां
ऋक्षसामच्चर्यचरथन्तरं च सुदेवा अगन्मामिता अभूम प्रजापते प्रजा अभूमवेत् स्वाहा हरिः ॐ मारीचं वाचं प्रपये मनोजयो प्रपये शामप्राणं प्रपये चक्षुः श्रोत्रं प्रपये वागोजः सहौजो मयि प्राणापानौ जन्मे चित्रं चक्षुर्वैदस्य मनसो वातिक्रमं बृहस्पतिर्मे ददधातो षण्णो भवतु भुवनस्य स्वरे भूर्भुवः स्वः कया निष्क्रा भुवनोति सदा विदः शका कया सतिष्ठया पिता कस्मा सत्यो मदानां मगुं लिष्टमत्सदन्नशः त्रिराजिदारुजे वशो हरिगुणः शकीनामविता दरिद्रिणां मा शतं भवास्यो देवी कया तन्नोत्या विक्रमन्दसे विघन्ना कया स्तोत्रविहाधर इन्द्र विश्वस्य राजति शन्नस्तुरिपरे शञ्चतुपरे शन्नो मित्रः शन्वरुणः शन्नो भवतु जमा शन्न इन्द्र बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवता कृशन्नस्तपतु सूर्यः सन्नः कनिक्रं देवः पर्जन्यो अभिवरिखतो अहानिशं भवन्तु नः शतं रात्रिः प्रतिदीयतां मा शन्न इन्द्राग्नि भवतामभोभिः शन्न इन्द्रावरुणारातहव्या शन्न इन्द्रापूषणा वाजसातौ शमिन्द्रा सोमा सुमिताय सन्नो देवीरभिष्टयापो भवन्तु पीतये सञ्जोरविस्रवन्तु नः श्योना पृथिविनो भवानि क्षराणि वेशनि दक्षानः शर्मशरथाः आपो हिष्ठामयो भुवस्तानोर्जे दधातना महेरणाय चक्षसे जो शिवतमो रसस्य भाजयते हनः औषधिरिव मातरः क्षमा अरङ्गमामवोजस्य क्षयाय जिन्वथ आपो जनयथा जनः द्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्ति वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधे त्रिगुं हमा मृत्स्यमा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मा मृत्स्याहं चक्षुषा सर्वाणि भूतानि समीक्षे तस्य चक्षुषा समीक्षामहे कृते त्रिगुं हमा जोक्ते षण्ऋषिजीभ्या संयोक्ते षण्ऋषिजीभ्या शम्मा नमस्ते हर्षे शोचिके नमस्ते स्वर्चिके अन्यास्ते स्वतपन्तु हेतयः पावकोऽस्मगो शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैर्नवे नमस्ते भगवन् यतः समीहसे यतो यतः समीहसे ततो न अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रिया न आपो खदयः सन्तु दुर्मित्र्यास्तस्मै सन्तुर्योऽस्मान् द्वेष्टिजं च भयं दिग्मः चक्षुर्देव हितं पुरस्ताच्युतं चरता पश्येम शरदः सतज्जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रभवाम शरदः शतमदीनाः श्याम शरदः शतं भूयश्च शरदः शतातः हरि ओं मा स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पयो खरीपपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः शान्तमय्यां मा ॐ विष्णोरराटमसि विष्णोः स्तोत्रेस्तो विष्णोः शिरोरसि विष्णो ध्रुवसि वैष्णवमसि विष्णवेत्वा ॐ अग्निर्देवता पातो देवता सूर्यो देवता चन्द्रमा देवता पशवो देवता रुद्रा देवता विद्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो
बलप्रमथनाय नमः सर्वभूतदमनाय नमः मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरकरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मा शिवो मे अस्तु सदाशिवम् ॐ शिवो नामास्वभितिस्ते पिता नमस्ते अस्तु मामाहिर्गुंषेः निवर्तयाम्यायुखेनान्त्याय प्रजननाय रायत्वोकाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितुर्दुरितानि पराशुव जतभद्रान्तन्न आशुव ॐ द्योः शान्तिरन्तरिक्षकं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वे खाम्बाय खवेदानामुरशो यत्साम सर्वे खावे वैनमेतद्वेदानामुरशेन विगिञ्चति ॐ शान्ति शान्ति शान्तिः अनेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्कर